नाभ्य आसीदन्तरिक्षगुंशीष्णो द्योः समवर्तता प्रतिमां भूमि दिशा लोकान् कल्पयन् जत्पुरुषेण हविका देवा जज्ञमतन्वता वसन्तो स्यासीदाज्यं ग्रीष्मैतमाशरद्भिः सप्ताशासन् परितैस्त्रिसप्तसमिधा कृताः देवा जज्ञजन्तन्वान् पशुमा जज्ञेन जज्ञमयजन्त देवास्थानि धर्माणि प्रथमान्यसन्नाते हनाकं महिमानः सचन्द्रचन्द्रपूर्वे साध्या सन्ति देवा तस्य तुष्टाभिदद्रूपमेति तन्मर्तस देवतमाजनमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवनन्तमसः परस्तात् तमेव विदितादिमृतमेति नान्यः पन्था विदते अनाया प्रजापति शरति गर्भे अन्तर्जायमाने तस्य जोनिं परिवसन्ति धीरा तस्मिन् तस्य भुवनानि विश्वा जो देवेभ्यो आदपतिजो देवानां पुरोहिता पूर्वजो देवेभ्यो जातो नमो रुचाय रुचं ब्राह्मण जनयन्तो देवा अग्रे तदभुवन्नाजस्तेवं ब्राह्मणो विद्यात् स देवा असन्वसि रात्रे पाशेन चतुर्हाणि